अहं प्रभाते उत्तिष्ठामि मातापितरौ प्रणमामि। अहं प्रभाते उत्तिष्ठामि मातापितरौ प्रणमामि। देवान् भक्तवरेण्यान् नत्वा पठने मतिं विधास्यामि। देवान् भक्तवरेण्यान् नत्वा पठने मतिं विधास्यामि। विना विलम्बं शालां गच्छन् पाठ्यांशान् अवगच्छामि। विना विलम्बं शालां गच्छन् पाठ्यांशान् अवगच्छामि। सर्वान् विषयान् सम्यगधीत्य बुद्धिविशदतां प्राप्नोमि। सर्वान् विषयान् सम्यगधीत्य बुद्धिविशदतां प्राप्नोमि। शिष्टाचारान् साधुविचारान् वृद्धिकरान् आकलयामि। शिष्टाचारान् साधुविचारान् वृद्धिकरान् आकलयामि। विद्याभ्यासाचारविचारैः सर्वश्रेष्ठतां विन्दामि। विद्याभ्यासाचारविचारैः सर्वश्रेष्ठतां विन्दामि।